सर्वसंकटनाशक श्रीगणपतिस्तोत्रम्। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाकुस्ते कारणान्त्वत्र वेदनो। इयं महेशते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च तेनीशः प्रसीद कृपयोद्धर। प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाकुस्ते कारणान्त्वत्र वेदनो। इयं महेशते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च तेनीशः प्रसीद कृपयोद्धर। प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः।
परापरब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि कृतं वाहनमाकुस्ते कारणान् त्वत्र वेदनो इयं महेशते लीला न पस्पर्शयतो मतिः त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु त्वमेकदन्तविघ्नेश देवशृण्वल्भकोक्तिवत् सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु श्रीविनायकते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवञ्च तेनीशः प्रसीद कृपयोद्धर प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः परापरब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि कृतं वाहनमाकुस्ते कारणान् त्वत्र वेदनो इयं महेशते लीला न पस्पर्शयतो मतिः त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु त्वमेकदन्तविघ्नेश देवशृण्वल्भकोक्तिवत् सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु श्रीविनायकते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवञ्च तेनीशः प्रसीद कृपयोद्धर प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः परापरब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि कृतं वाहनमाकुस्ते कारणान् त्वत्र वेदनो इयं महेशते लीला न पस्पर्शयतो मतिः त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः
अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत् सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवञ्च तेनीशः प्रसीद कृपयोद्धर। प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाकुस्ते कारणान्त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत् सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवञ्च तेनीशः प्रसीद कृपयोद्धर। प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाकुस्ते कारणान्त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत् सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं।
न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवञ्च तेनीसः प्रसीद कृपयोद्धर प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाकुस्ते कारणान् त्वत्र वेदनो। इयं महेशते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवञ्च तेनीसः प्रसीद कृपयोद्धर प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाकुस्ते कारणान् त्वत्र वेदनो। इयं महेशते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवञ्च तेनीसः प्रसीद कृपयोद्धर प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः।
त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीरिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणान् त्वत्र वेदनो। इयं महेशते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धर। प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्मसमीरिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणान् त्वत्र वेदनो। इयं महेशते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनाञ्च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देव शृण्वल्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्ड्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धर। प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे।